राधेकृष्ण। श्रीरामचन्द्र अष्टकम्। वेदान्तगानं सकलैः समानं हृतारिमानं त्रिदशप्रधानं गजेन्द्रयानं विगतावसानं श्रीरामचन्द्रं सततं नमामि। श्यामाभिरामं नयनाभिरामं गुणाभिरामं वचनाभिरामं विश्वप्रणामं कृतभक्तकामं श्रीरामचन्द्रं सततं नमामि। लीलाशरीरं रणरङ्गधीरं विश्वैकसारं रघुवंशहारं गम्भीरवादं जितसर्ववादं श्रीरामचन्द्रं सततं नमामि। कले कृतान्तं स्वजने विनीतं सामोपगीतं मनसा प्रतीतं रागेण गीतं वचनादतीतं श्रीरामचन्द्रं सततं नमामि। श्रीरामचन्द्रस्य वराष्टकं त्वां मयेरितं देवि मनोहरं ये पठन्ति शृण्वन्ति गृह्णन्ति भक्त्या ते स्वीयकामन् प्रलभन्ति नित्यम्। इति श्रीरामचन्द्राष्टकम्।